हरिः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिश्चीद सादलम् तैत्तिरीयोपनिषदः इदानीं तावत् सलक्षणघनपाठी के पाण्डुरङ्गाचार्यः हरिः ॐ शिक्षावल्ली शन्नो मित्रश्चं वरुणः शन्नो भवत्वर्यमान् शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तामः इत्युक्तशिक्षाध्यायः सकग्नौ यशः सहनौ ब्रह्मवर्चसम् अथातस्संहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासंहिता इत्याचक्षते अथाधिलोकम् पृथिवीपूर्वरूपम् द्यौरुत्तररूपम् आकाशसन्धिः वायुस्सन्धानम् इत्यधिलोकम् अथाधिज्यौतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतस्सन्धानम् इत्यधिज्यौतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्त्युत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यधिविद्यम् अथाधिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यधिप्रजम् अथाध्यात्मम् अधरागनुः पूर्वरूपम् उत्तरागनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति मामहासंहिताः य एवमेतामहासंहिता व्याख्याता वेद सन्धीयते प्रजया पाशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यच्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृताः सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देव धारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवन् ब्रह्मणः कोशोऽसि मेधयापि जितः श्रुतं मे गोपाय आपकन्तीवितन्वामा कुर्वाणातीरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावक लोमशान् पशुभिः सहस्वागा आवायन्तु ब्रह्मचारिणः स्वागा विमायन्तु ब्रह्मचारिणः स्वाहा
प्रमायन्तु ब्रह्मचारिणः स्वाहा दमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोजने सा निस्वाहा श्रेयानि तस्य सोषा निस्वाहा तन्त्वाभगप्रविशा निस्वाहा सभाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे निभकाकन्त्वजिमृजे स्वाहा यथा पप्रपकायन्ति यथा मासा अहर्जरन् एवं मा ब्रह्मचारिणः घातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभागि प्रमापत्यस्व भूर्भुवस्सु वरिजिवा एतास्तिस्रो व्याहृतयः तासामुखस्मै तां चतुर्थीम् माहाचमस्य प्रवेदयते मह इति तत्ब्रह्म स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुव इत्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंसि महीयन्ते भूरिति वा ऋचः भुव इति सामानि सुवरिति यजुगुंसि मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यामः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः कायो वेद स वेद ब्रह्म सर्वेऽस्मै देवाः बलिमापगन्ति स य एषोऽन्तर्हृदय आकाशः कस्मिन्नयं पुरुषो मनोमयः अमृतो किरण्मयः अन्तरेण तालुके य एषस्तन इव बलम्बते सेन्द्रयोनिः यत्रासौके शान्तो विवर्तते व्यपोह्यशीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरम् ब्रह्म सत्यात्मप्राणारामम् मम आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयो व्योमा स्वा पृथिव्यन्तरिक्षम् द्यौर्दिशो वान्तर दिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानोपाम उदानः समानः चक्षुश्रोत्रम् मनोवाक्त्वक् चर्ममागुम् सद्नुस्नावास्थि मज्जा एतदधिविधाय ऋषिरवोचति पाङ्कम् वा इदगुम् सर्वम् पाङ्के नैव पाङ्कद्स्पृणोतीति ओमिति ब्रह्म ओमितीदगुम् सर्वम् ओमित्येतदनुकृतिगस्म वा अप्योश्रावजे त्याश्रावयन्ति
ओमिति सामानि गायन्ति ओगुं शोमिति शस्त्राणि शगुंसन्ति ओमित्यध्वर्यप्रतिगरन् प्रतिगृणाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाथ ब्रह्मोपाप्नवामीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचा राठीतरग तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः तद्धितपस्तद्धितपग अहं वृक्षस्य रेलिवा कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणगुं सवर्चसन् सुमेधा अमृतोक्षितव इति त्रिशङ्कोर्वेदानु वचनन् वेदमनूच्याचार्योऽन्ते वासिनमनु शास्ति सत्यं वद धर्मं चर स्वाध्याया मा रामरग आचार्याय प्रियं धममाहृत्य प्रदातन्तुं मा व्यवच्छेत्सीः सत्यान्न प्रपदितव्यं धर्मान्न प्रपदितव्यं कुशलान्न प्रपदितव्यं भूत्यैन प्रपदितव्यं स्वाध्याय प्रवचनाभ्यां न प्रपदितव्यं देवपितृकार्याभ्यां न प्रपदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रस्पृशितव्यं श्रद्धया ध्येयम् अश्रद्धया ध्येयं श्रिया ध्येयं ह्रिया ध्येयं भिया ध्येयं संविदा ध्येयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा भास्यात् एतत्र ब्राह्मणाः सम्मातृषिणः युक्ता अयुक्ताः अलूखा धर्मकामास्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अथाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मातृषिणः युक्ता अयुक्ताः अलूखा धर्मकामास्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एषा वेदो उपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रश्चं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मवादिशं प्रथमवादिशं
सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीन्माम् आवीद्वक्तारम् ॐ शान्तिः शान्तिः शान्तिः।